सच्चिदानंदरूपाय विश्वोत्पत्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। राजोवाच यया गुप्तसहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्याभुभुजे श्रियं भगवन्स्तन्ममाख्याहि वर्मनारायणात्मकं यथा तदायिनः शत्रून् येन गुप्तो जयन्मृते। श्रीशुक उवाच वृदपुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैगमनाशृणु। विश्वरूप उवाच दौदाङ्ग्रिपाणि राजम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यदश्युचिः नारायणमयं वर्मा सन्नहे भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यतोरसि मुखे शिरस्यानुपूर्व्यात् ओंकारादीनि विन्यसेत् ओं नमो नारायणायेति विपर्यायमथापि वा करन्यासं तदकुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यं कुष्ठपर्वसु न्यसे हृदय ओंकारं विकारामनुमूर्धनि शकारं तु भ्रुवोर्मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयोर्युज्य नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्भुदः। सविसर्गं पडन्तं तद् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरिक्षां न्यस्तां कृपद्मपदकेन्द्रपृष्ठे दरारिचर्मासि गतेषु चाप पाशान्दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावडुवामनोव्यात् त्रिविक्रमख्ये वधु विश्वरूपः दुर्गेष्वडव्याजिमुगादिषु प्रभु पायात् नृसिंहो असुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपदंश्च गर्भाः रक्षत्वसौ मात्वनि यज्ञकल्पः स्वधं श्रयो नीदधरो वराः रामो त्रिकूटेश्वतविप्रवासे
सलक्ष्मणो व्याद्भरदाग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादाद् नारायणपादुनरश्च हासाद् दत्तस्त्वयोगाधथयोगनाथः पायाद्गुणेशा कबिलकर्मबन्धाद् सनल्कुमारो वधुकामदेवाद् हयशीर्षामां पथि देवहेलनाद् देवर्षिवर्य पुरुषार्चनान्तराद् कूर्मो हरिर्मा निरयातशेषाद् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वात्भयादृशभो नर्जिदात्मा यज्ञश्च लोगादवदाञ्जनादान्द् बलोगणार्क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधाद् बुद्धस्तुपागण्डगणात् प्रमादाद् कल्किकले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्दासङ्गमवात्त वेणुः नारायणप्राह्न उदात्त शक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उदार्थरात्रे निषीध हे गोवधु पद्मनाभः श्रीवल्सधामा पररात्र ईशः प्रत्योष ईशो सिदरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्दा नरदिग्मनेमी भ्रमत्समन्दात् भगवत्प्रयुक्तं दन्तक्तिदन्तक्त्यरिसैन्यमाशु कक्षं यदा वादसगो उदाशः यद्धेशमस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजित प्रियासी कूष्माण्डवैनायक रक्षरक्षो भूतग्रहाञ्चूर्णय चूर्णयारिन् त्वं यादुधान प्रमथ प्रेतमातृ पिशाच विप्रग्रह घोर दृष्टिन् धरेन्द्र विद्रावय कृष्ण पूरितो भीमस्वनोरे हृदयानिकम्भयन् त्वं तिक्मधारासि वरारि सैन्यः ईश प्रयुक्तो मम चिन्ति चिन्ति चक्षुंषि चर्मच्छदचन्द्रजादय द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूद् केतुभ्यो नृभ्य एव च सरीसृभेभ्यो दंश्रेभ्यः भूधेभ्यो भोभ्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यः येन श्रेयप्रदीपकाः गरुडो भगवान् स्तोत्र स्तोभचन्दोमय प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनस्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि।
प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यदैकात्म्यानुभावानां विकल्पारहितस्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पादु सर्वै स्वरूपैर्न सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्दाद् अन्तर्बहिर्भगवान् नारसिंह प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यसिञ्च सायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः सात्वसात्स विमुच्यते न कुतश्चिभयं तस्य विद्यां धारयतु भवेद् राजतस्युग्रहादिभ्यः व्याक्रादिभ्यश्च कर्हिचित् इमां विद्यामुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ सा मरुधन्वनि तस्योपरि विमानेन गन्धर्वापदिरेकता ययौ चित्ररथस्त्रीभिर्वृधो यत्र द्विचक्षयः गगन्नान्यपदत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनात् अस्तीन्याधाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम सुमन्वगाद् श्रीशुक उवाच ययितं शृणुयात् काले यो धारयति चातृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एदां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं भुभुजे विनिर्जित्य मृते असुरान् न भोग्यवस्तु निननागपृष्ठं न सिद्धिलाभं परमेशकांक्षे प्रसन्नमन्तस्मितसुन्दरं ते मुखाम्बुजं दर्शय सन्ततं मे सर्वत्र गोविन्द।